नमो महद्भ्यः क्षुल्लकेभ्यश्चवो नमो नमो रथिभ्यो रथेभ्यश्चवो नमो नमो रथेभ्यो रथपतिभ्यश्चवो नमो नमः सेनाभ्यस्सेनानिभ्यश्चवो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्चवो नमो नमः सक्षद्भो रथकारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्चवो नमो नमः सुकृद्भो धन्वकृद्भ्यश्चवो नमो नमो मृगयुभ्यश्वनिभ्यश्चवो नमो नमः श्वभ्यश्वपतिभ्यश्चवो नमः नमो भवाच रुद्राच शर्वाश पशुपतये च नमो नीलग्रीवाच शितिकण्ठाय च नमः कपर्तिने च व्युक्तकेशाय च नमः सहस्राक्ष्याय च शतधन्वने च नमो गिरिशाच शिपिविष्ठाय च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरिशीयसे च नमो वृद्धाय च समृद्वने च नमो अग्र्याय च प्रथमाय च नमः शवे च जिराय च नमः शीघ्रियाय च शीघ्राय च नमो भूर्म्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च